सेकेण्ड् दशकं सूर्यस्पर्धि किरीटम् ऊर्ध्वतिलक प्रोद्भासि फालान्तरं कारुण्याकुल नेत्रमार्द्र हसितोल्लासं सुनासापुटं गण्डोद्यत् मकराभ कुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं त्वत् रूपं वनमाल्य हारपटल श्रीवत्स दीप्तं भजे केयूराङ्गत कङ्कणोत्तम महारत्नाङ्गुलीय अङ्कित श्रीमद्बाहु चतुष्क सङ्गतगदा शङ्खारि पङ्केरुहा काञ्चित् काञ्चन काञ्चिलञ्चित लसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुज द्युतिपदां मूर्तिं तवार्तिच्छिदं यत् त्रैलोक्य महीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत् रूपम् आश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्ताङ्घ्रिमधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टम् अच्युत विभो त्वत्रूपमानोज्ञक प्रेमस्थैर्य मयात् अचापलबलात् चापल्य वार्तोदभूत् लक्ष्मीः तावक रामणीयक हृता एव अयं परेषु अस्थिरे इति अस्मिन् अन्यतपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एतावद्ध्यान गुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेषु येष वसति स्थिरैव दयित प्रस्थावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्तसन्दोहनं त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयति अङ्गकं व्यासिञ्चित् अपि शीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्याभिहितो योगः स योगाद्वयात् कर्मज्ञानमयात् भृशोत्तरमतरो योगीश्वरैः गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकाशात्मिका भक्तिः निश्चममेव विश्वपुरुषैः लभ्या रमावल्लभ निष्कामं नियत स्वधर्मचरणं यत् कर्मयोगाभिधं तत्
दूर्येत्यफलं यदोपनिषद् ज्ञानोपलभ्यं पुनः तत्त्वत् व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्यादीयसी श्रेयसी अन्यासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथे अथवापि उचितताम् आयान्ति किं तावता क्लिष्टातर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वं ऋते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिः तु कथा रसामृतचरी निर्मञ्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तल्वती सद्यः सिद्धिकरी जयति अयि विभो स एवास्तु मे त्वत्पदप्रेमप्रौढी रसार्द्रता द्रुततरं वातालयादीश्वर थर्ड दशकं पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममो अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदा क्लिष्टं कष्टं तव चरणसेवा रसभरे अपि अनासक्तं चित्तं भवति बत विष्णो गुरु दयां भवत्पादाम्भोज स्मरणरसिको नामनिवहान् अहं गायं कुहचन विवत्स्थ्यामि विजने कृपा ते जाता चेत् किम् इव न हि लभ्यं तनुभृतां मदीह्यक्लेशौघ प्रशमनदशानाम कियती न के लोके अस्मिन् अनिशम् अयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिम् असक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः चरन्ति ईश स्वैरं सतत परिनिर्भात परचित् सदानन्द अद्वैत प्रसर परिमग्नाः किम् अपरम् भवद्भक्तिः स्फीता भवतु मम सैव प्रशमये दशेशक्लेशौघं न खलु हृदि सन्देहकणिकाः न चेद्व्यासस्योक्तिः तव च वचनं न एगमवचो भवेन्मिथ्यारथ्या पुरुषवचन प्रायम् अखिलं भवद्भक्तिः तावत् प्रमुखमधुरा त्वत्
गुणरसा किमपि आरूढा चेत् अखिल परितापप्रशमने पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिला महानन्दाद्वैतं दिशति किमतः प्रार्थ्यम् अपरं विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तो करमपि च ते पूजनविधौ भवान्मूर्त्या लोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रबुधादिव्याधिप्रसभचलिते मामकहृदि त्वदीयं तत् रूपं परमसुखचित्रूपमुदीयात् उदञ्चत् रोमाञ्चो गलित बहु हर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशम पीडा परिभवा मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनो भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिः ते मा भूद्वरद गतभारं प्रशमय भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैः भूयोभिः तव हि करुणा यावत् उदीयात् अहं तावद्देव प्रहित विविधार्थ प्रलपितः पुरः क्लिप्तोपादे वरद तव नेष्यामि दिवसा यथा शक्तिव्यक्तं नति नुति निषेवा विरचय